स्निह्यति यस्तव पुत्रे मुह्यति सनमायिकैः पुनः शोकैः द्रुह्यति यः स तु नश्येदित्यवदत्ते महत्त्वं ऋषिवर्यः. स्निह्यति यः विसर्ग changes to su there. Tava, yes tava because of sandhi. Putre muhyati saha visarga is dropped because of sandhi. Na mayikaihi visarga changes to upadhamaniya. Punaha mayikaif punaha because of sandhi. Punaha visarga changes to sh. Shokaihi punah shokaihi. Snihyati yastava putre मुह्यति सनमायिकैः पुनः शोकैः. द्रुह्यति यः विसर्ग changes to s. सः यः सः because of sandhi. सः विसर्ग is dropped because of sandhi. Tu नश्येत tu in the end changes to d. इति नश्येदिति अवदत् नश्येदित्यवदत् because of sandhi. ते महत्त्वं ऋषिवर्यः is a compound word. महत्त्वं ऋषिवर्यः. द्रुह्यति यः स तु नश्येदित्यवदत्ते महत्त्वं ऋषिवर्यः. स्निह्यति यस्तव पुत्रे मुह्यति सनमायिकैः पुनः शोकैः द्रुह्यति यः स तु नश्येदित्यवदत्ते महत्त्वं ऋषिवर्यः. जेष्यति बहुतरदैत्यान्नेष्यति निजबन्धुलोकममलपदं श्रोष्यसि सुविमलकीर्तिरस्येति भवद्विभूतिमृषिरूचे. जेष्यति बहुतरदैत्यान् is a compound word. नेष्यति निजबन्धुलोकम् is a compound word. धास् महाप्रणः. अमलपदम् is a compound word. निजबन्धुलोकममलपदं. जेष्यति बहुतरदैत्यान्नेष्यति निजबन्धुलोकममलपदं. श्रोष्यसि सुविमलकीर्तिः is a compound word. Visarga changes to repha or r. Asya suvimalakirtirasya because of sandhi. Iti asyeti because of sandhi. Suvimalakirtirasyeti. Bhavadvibhutim is a compound word. Both bhasa mahapranah. Rishihi bhavadvibhutim rishihi. Visarga changes to repha. Uche rishiruche because of sandhi. Shroshyasi suvimalakirtirasyeti bhavadvibhutim rishiruche. जेष्यति बहुतरदैत्यान् नेष्यति निजबन्धुलोकममलपदं श्रोष्यसि सुविमलकीर्तिरस्येति भवद्विभूतिमृषिरूचे. अमुनैव सर्वदुर्गन्तरितास्थ कृतास्थमत्र तिष्ठध्वं हरिरेवेत्यनभिलपन्नित्यादि त्वामवर्णयत्स मुनिः. अमुना eva amunaiva because of sandhi. Sarvadurgam is a compound word. Taritastha, the last tha is mahapranah. Sarvadurgam taritastha because of sandhi. Anuswara changes to nu there. Kritastham is a compound word. The second tha is mahapranah. Atra kritastham tishtadhvam. Tha and dhar mahapranah. अमुनैव सर्वदुर्गन्तरितास्थ कृतास्थमत्र तिष्ठध्वं. हरिः विसर्ग changes to repha. एव हरिरेव because of sandhi. इति हरिरेवेति because of sandhi. अनभिलपन् भास् महाप्रणः. हरिरेवेत्यनभिलपन् because of sandhi. इत्यादि त्वाम् अवर्णयत् त्वामवर्णयत्. सः विसर्ग is dropped because of sandhi. मुनिः हरिरेवेत्यनभिलपन्नित्यादि त्वामवर्णयत् स मुनिः. अमुनैव सर्वदुर्गन्तरितास्थकृतास्थमत्र तिष्ठध्वं हरिरेवेत्यनभिलपन्नित्यादि त्वामवर्णयत् स मुनिः.
गर्गेऽथ निर्गतेऽस्मिन्नन्दितनन्दादिनन्द्यमानस्त्वं मद्गदमुद्गतकरुणो निर्गमय श्रीमरुत्पुराधीश. गर्गे अथ थास् महाप्रणः गर्गेऽथ बिकास् ऑफ सन्धि निर्गते अस्मिन् निर्गतेऽस्मिन् बिकास् ऑफ सन्धि नन्दितनन्दादि नन्द्यमानः all together is a compound word नन्दितनन्दादि नन्द्यमानः. Visarga changes to s there. Tvam नन्दितनन्दादि नन्द्यमानस्त्वं because of sandhi. गर्गेऽथ निर्गतेऽस्मिन् नन्दितनन्दादि नन्द्यमानस्त्वं. मद्गदम is a compound word. उद्गतकरुणः is a compound word. मद्गदम उद्गतकरुणः. Udgatakarunah becomes Udgatakarunno because of sandhi. Nirgamaya Shrimarutpuradhisha is a compound word. Dhas Mahapranah. Madgadam Udgatakarunno Nirgamaya Shrimarutpuradhisha. Gargetha Nirgatesmin Nanditanandadi Nandyamanastvam. मद्गदमुद्गतकरुणो निर्गमय श्रीमरुत्पुराधीश.